यस्य कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणे गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्षेत् चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानां सुपथा रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता रक्षाहीनं तु यथानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदि चेचुभमात्मना कवचेनावृतो नितं यत्र यत्रैव गच्छति तत्र तत्र लाभस्य विजय सर्वकामिका यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परम ऐश्वर्यम् अतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेषु अपराजिता त्रिलोक्ये तु भवेत् पूज्य कवचेनावृता पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रत्ययो नित्यं त्रिसन्ध्यं श्रद्धा समन्विताः देवी कला भवेत् तस्य त्रिलोक्ये सपराजिताः जीवेद् वर्षतं समग्रम् अपृत्यु विवर्जिताः नश्यन्ति व्याधयः सर्वे लूता विस्फोटकादयाः स्थावरं जङ्गम चैव कृत्रिम चापि यद्विषम् अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखे चरश्चैव जलजश्चोपदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षा चराघोरा डाकिनी महाबला ग्रहभूत पिशाचश्च यक्ष गन्धर्व राक्षसाः ब्रह्म राक्षस वेताला कुष्माण्डा भैरवादयाः नश्यन्ति दर्शनातस्य कवचेन हृदि संस्थिते मनोर्नाति भवेद्राज्ञस्ते जो वृद्धिकरं परं यशसः वर्धते सोऽपि कीर्तिमण्डित भूतले जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद् भूमण्डलं धत्ते शशेलवनकाननं आवतिष्ठन्ति मेदिन्यां सन्तति पुत्रपौत्रिकीः देहान्ते परमं स्थानं यत्सुरेरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते ओमिति श्रीदिव्या कवचं सम्पूर्णम्।